श्री नारायण वासुदेवा ये सच्चिदानंद सद्गुरु साईनाथ महाराज के जय। कर चरण कृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा अपराधं वेतं वा सर्वमेतत् क्षमस्व। जय जय करुणाब्धे श्री प्रभो साईनाथ श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। राजा श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। हरि ओम। आकृष्णेन रजसा वर्धमानो निवेशयं व्रतं वर्धं च हिरण्येन सविता रतेना देवो जाति भुवनानि पश्यन्। आकाशात् पतितत्तोयं यथा गच्छति सागरम् सर्वदेव नमस्कारं केशवा प्रतिगच्छति। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायंकाले पूजनार्थे ध्यानार्थे अवहानार्थे समर्पयामि तथा च विलेपनार्थे चंदनं समर्पयामि। श्रीखंडं चंदनं दिव्यं गंधाढ्यो सुमनोहरं विलेपनं सुरश्रेष्ठं चंदनं प्रतिगृह्यताम्। चंदनं समर्पयामि। चंदनस्योपरि अलंकारार्थे अक्षतां समर्पयामि। अहिरिव भोगैः वर्जयति बाहुञ्जायां हेतिं परिबाधमानः हस्तग्नो विश्वाभयोनानि विदवान् पुमां पुमागुजं परिपातु विश्वतः। हरिद्रादि कुंकुम नाना परिमल सौभाग्य मंगल द्रव्याणि समर्पयामि। माल्यादिने सुगंधिने मालत्यादिने वै प्रभो मया ऋतानि पूजार्थं पुष्पाणि प्रतिगृह्यताम्। ऋतुकालोद्भव पुष्पं समर्पयामि। सायंकाले उपहार नैवेद्यं निवेदयामि। हरि ओम। प्राणदा अपानदा व्यानदा वर्योदा वर्योर्दाः अन्यास्ते अस्मदबन्धु हेतयः पावको अस्मभ्यग्नो शिवो भव। चतुष्कोणमण्डलोपरि नैवेद्यपात्रं निधायेत्। गायत्री मन्त्राणि पात्रान् सम्प्रोक्षयेत्। धेनुमुद्रयाम् अमृतीकृत्य ग्रासमुद्रयां प्रादर्शयेत्। नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यमध्ये पाणिं समर्पयामि। पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। शेषोपचारार्थे प्रार्थनापूर्वक नमस्कारं करोमि। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय।